ॐ श्री गणेशाय नमः। अथ श्री गणेशावतार स्तोत्रम्। आङ्गिरस उवाच। अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता च सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता च आकुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः। लंबोदरावतारो वै क्रोधसुरनिबर्हणः। आकुगः शक्तिब्रह्माशान् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः। विघ्नराजावताराश्च शेषवाहन उच्यते। ममासुरप्रहन्ता च विष्णुब्रह्मेति वाचकः। धूम्रवर्णावताराश्च अभिमानासुरनाशकः। आकुवाहनतां प्राप्तः शिवात्मकः शव उच्यते। एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः। स्वानन्दवासकारीशा गणेशा नः प्रकथ्यते। स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीला भविष्यति सुपुत्रका। संयोगे मौनभावस्य समाधिः प्राप्यते जनैः। अयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मक गणेशानो ब्राह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्ट्वा सर्वब्रह्मसुपुत्रका। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परमं गुह्यां कथितां वत्सतेऽखिलां। भजत्वं सर्वभावेन गणेशां ब्रह्मनायकां। पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरस उवाच। अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्।
अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ताश सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ताश आकुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हणः आकुगः शक्तिब्रह्माशान् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः विघ्नराजावताराश्च शेषवाहन उच्यते ममासुरप्रहन्ताशा विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च अभिमानासुरनाशकः आकुवाहनतां प्राप्तः शिवात्मकः शव उच्यते एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः स्वानन्दवासकारीशा गणेशानः प्रकथ्यते स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति मया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्राह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नाना शान्ति प्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपाशा योग शान्तिः प्रकीर्तिता योगस्य योगता दृष्ट्वा सर्वब्रह्म सुपुत्रका न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परमं गुह्यां कथितां वत्सतेऽखिलां भजत्वं सर्वभावेन गणेशां ब्रह्मनायकां पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाय नमः। आंगिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ताश सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ताश आकुवाहनगः स्मृतः महोदर इति ख्यातो
ज्ञान ब्रह्म प्रकाशकः मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हणः आकुगः शक्ति ब्रह्माशान् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः विघ्नराजावताराश्च शेषवाहन उच्यते ममासुरप्रहन्ताशा विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च अभिमानासुरनाशकः आकुवाहनतां प्राप्तः शिवात्मकः शव उच्यते एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः स्वानन्दवासकारीशा गणेशा नः प्रकथ्यते स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति मया तत्र स्वयं लीला भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्राह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नाना शान्ति प्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपाशा योग शान्तिः प्रकीर्तिता योगस्य योगता दृष्ट्वा सर्वब्रह्म सुपुत्रका न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परमं गुह्यां कथितां वत्सतेऽखिलां भजत्वं सर्वभावेन गणेशां ब्रह्मनायकां पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाय नमः। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ताश सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ताश आकुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञान ब्रह्म प्रकाशकः मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हणः आकुगः शक्ति ब्रह्माशान् तस्य धारक उच्यते
विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः विघ्नराजावताराश्च शेषवाहन उच्यते ममासुरप्रहन्ताशा विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च अभिमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः शव उच्यते एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः स्वानन्दवासकारीशा गणेशा नः प्रकथ्यते स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि मया तत्र स्वयं लीला भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्राह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपाशा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्ट्वा सर्वब्रह्मसुपुत्रका न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परमं गुह्यां कथितां वत्सतेऽखिलां भजत्वं सर्वभावेन गणेशां ब्रह्मनायकां पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाय नमः। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ताश सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ताश आकुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हणः आकुगः शक्तिब्रह्माशान् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः विघ्नराजावताराश्च शेषवाहन उच्यते ममासुरप्रहन्ताशा विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च अभिमानासुरनाशकः आखुवाहनतां प्राप्तः
शिवात्मकः सब उच्यते। एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। येषां भजनमात्रेण स्व ब्रह्म प्रधारकाः स्वानन्दवासकारीशा गणेशा नः प्रकथ्यते। स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीला भविष्यति सुपुत्रका। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। अयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्राह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपाशा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्ट्वा सर्वब्रह्म सुपुत्रका। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परमं गुह्यां कथितां वत्सतेऽखिलां। भजत्वं सर्वभावेन गणेशां ब्रह्मनायकां। पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता च सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता च आकुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः। लंबोदरावतारो वै क्रोधसुरनिबर्हणः। आकुगः शक्तिब्रह्माशान् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः। विघ्नराजावताराश्च शेषवाहन उच्यते। ममासुरप्रहन्ताशा विष्णुब्रह्मेति वाचकः। धूम्रवर्णावताराश्च अभिमानासुरनाशकः। आकुवाहनतां प्राप्तः शिवात्मकः सब उच्यते। एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। येषां भजनमात्रेण स्व ब्रह्म प्रधारकाः स्वानन्दवासकारीशा गणेशा नः प्रकथ्यते। स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः।
स्वानन्दभजनेनैव लीलास्तत्र भवन्ति मया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावस्य समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्राह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नाना शान्ति प्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपाशा योग शान्तिः प्रकीर्तिता योगस्य योगता दृष्ट्वा सर्वब्रह्म सुपुत्रका न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परमं गुह्यां कथितां वत्सतेऽखिलां भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान समृद्ध्यादि प्रदं भावी न संशयः धर्मार्थ काम मोक्षाणां साधनं ब्रह्मदायकं भक्ति दृढ़करं चैव भविष्यति न संशयः श्री गणेशाय नमः। आंगिरस उवाच अनंता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ताश सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ताश आकुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्म प्रकाशकः मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हणः आकुगः शक्तिब्रह्माशान् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः विघ्नराजावताराश्च शेषवाहन उच्यते ममासुरप्रहन्ताशा विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च अभिमानासुरनाशकः आकुवाहनतां प्राप्तः शिवात्मकः शव उच्यते एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्व ब्रह्म प्रधारकाः स्वानन्दवासकारीशा गणेशा नः प्रकथ्यते स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति मया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावस्य समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्राह्मणस्पतिवाचकः
तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्ट्वा सर्वब्रह्मसुपुत्रका। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परमं गुह्यां कथितां वत्सतेऽखिलां। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता च सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता च आकुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः। आकुगः शक्तिब्रह्माशान् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः। विघ्नराजावताराश्च शेषवाहन उच्यते। ममासुरप्रहन्ता सा विष्णुब्रह्मेति वाचकः। धूम्रवर्णावताराश्च अभिमानासुरनाशकः। आकुवाहनतां प्राप्तः शिवात्मकः शव उच्यते। एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः। स्वानन्दवासकारीशा गणेशा नः प्रकथ्यते। स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रका। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। अयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मक गणेशानो ब्राह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्ट्वा सर्वब्रह्मसुपुत्रका। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परमं गुह्यां
कथितां वत्सतेऽखिलां भजत्वं सर्वभावेन गणेशां ब्रह्मनायकां पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता च सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता च आकुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हणः आकुगः शक्तिब्रह्माशान् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः विघ्नराजावताराश्च शेषवाहन उच्यते ममासुरप्रहन्ता च विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च अभिमानासुरनाशकः आकुवाहनतां प्राप्तः शिवात्मकः शव उच्यते एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः स्वानन्दवासकारीशा गणेशा नः प्रकथ्यते स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति मया तत्र स्वयं लीला भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्राह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नाना शान्ति प्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योग शान्तिः प्रकीर्तिता योगस्य योगता दृष्ट्वा सर्वब्रह्म सुपुत्रका न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परमं गुह्यां कथितां वत्सतेऽखिलां भजत्वं सर्वभावेन गणेशां ब्रह्मनायकां पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः
श्रीगणेशाय नमः। आङ्गिरशुवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावताराश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता च सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता च आकुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हणः आकुगः शक्तिब्रह्माशान् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायां शौर्यमात्मधरः स्मृतः विघ्नराजावताराश्च शेषवाहन उच्यते ममासुरप्रहन्ता च विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च अभिमानासुरनाशकः आकुवाहनतां प्राप्तः शिवात्मकः शव उच्यते एते अष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः स्वानन्दवासकारीशा गणेशानः प्रकथ्यते स्वानन्दे योगभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नहरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति मया तत्र स्वयं लीला भविष्यति सुपुत्रका संयोगे मौनभावस्य समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्राह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नाना शान्ति प्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपाशा योग शान्तिः प्रकीर्तिता योगस्य योगता दृष्ट्वा सर्वब्रह्म सुपुत्रका न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परमं गुह्यां कथितां वत्सतेऽखिलां भजत्वं सर्वभावेन गणेशां ब्रह्मनायकां पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः।